जनुषां च हरायुषां तु सुप्तः प्रबोधनसमास्ति तदा विसृष्टिः पञ्चाशदब्दमधुना स्वभयोद्र रूपम् एकं परार्धमतिविद्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् मैम I have a doubt ma'am पश्चाद्दिनावतरणे should I split like that or पश्चाद्दिनावतरणे I should split like that ma'am It is avatarane, so you cannot split it like that. You need to tell it as a whole word. Bhuman पश्चाद् पश्चात् दिनावतरणे च भवद् विलासा. It is better not to split. पश्चाद्दिनावतरणे च भवद्विलासान् a single word As a single okay word, it would be better. okay Very nice. Next, anybody who wants to say? Lakshmi ma'am. Okay, Lakshmi ji, say. दीनावसाने दसरोजयोनिः सुषुब्धिकामस्त्वयि सन्निलिल्ये जगन्ति च जठरं समीयुः तदेतमो मेहार्न वनं वमास विश्वम्. Shall I repeat once again, ma'am? Second line one more time. जगन्ति च त्वज्जठरं समीयुः तदेदमे कार्णवमास विश्वम्. जगन्ति च त्वज्जठरं समीयुः तदेतमेहार्नवमास विश्वम्. तवैव वेशपनिराजशेषे जलैकशेष भुवने स्मशेषे आनन्तसान्त्रानुभव स्वरूपः स्वयोगनिद्रा परिमुद्रिदात्मा. Yes, very nice. One more line. One more is there. Finish that also. कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्या दिसदा किलादौ त्वया प्रसुप्तं परिसुप्तशक्ति प्रजेन तत्र किल जीवदाम्ना. Very nice. Here, don't break when there is Shakti. After Shakti, don't give a break. Okay? Okay, ma'am. Okay. The eighth one. Sri Devi ji, can you repeat? चतुर्युगाणां च सहस्रमेवम् चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा कालाख्यशक्तिः प्रथमः प्रभूता प्राबोधयत्वां किल विश्वनाथ. प्राबोधयत्वां किल विश्वनाद. Okay, we'll do the first two lines. चतुर्युगानां च सहस्रमेवं त्वयि
पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा Here one. प्रबोधयत्वां किल विश्वनाथ. I'll tell once, you tell again. Okay. Okay. चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ. चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ. प्राबोधयत्वां किल विश्वनाथ. चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ. Very nice. Next. मैम एक्सक्यूज मी, Ah, लास्ट सेकंड स्टैंडा में प्रबोधன்னு இருக்கு மேம். பிரபோத பிராபோத. Prabodh. ஓகே மேம், தேங்க் யூ. Okay. After Sridevi ji. Saraswati ma'am. Saraswati ji. Yes. You repeat this 8th one, then you tell the 8th one, then you can repeat the 9th one. Okay. Yes ma'am. चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरुद्वितीये कालाख्यशक्तिं प्रथमप्रबुद्धा प्रबोधयत्वां किल विश्वनाथ. Kalakhya Shaktim. It is not Shaktim, it is Shakti. So Shaktif Prathama. Okay. Okay. कालाख्यशक्ति प्रथमप्रबुद्धा प्रबोधयत्वां किल Prabodhayatvam. प्राबोधयत्वां किल विश्वनाथ. 9th one. Okay. विबुध्य च त्वं जलगर्भशायिन्. विबुध्य च त्वं जलगर्भशायिन् विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान्. विलोक्य लोकान् अखिलान् प्रलीनान् विलोक्य लोकान् अखिलान् प्रलीनान्. तेष्वेव सूक्ष्मात् मतया निजान्तः. तेष्वेव सूक्ष्मात् मतया निजान्तः. तेष्वेव सूक्ष्मात् मतया निजान्तः. तेष्वेव सूक्ष्मात् मतया निजान्तः. स्थितेषु विश्वेषु ददाथ दृष्टिम्. स्थितेषु विश्वेषु ददाथ दृष्टिं स्थितेषु विश्वेषु ददाथ दृष्टिं. Very nice. One more time. स्थितेषु विश्वेषु ददाथ दृष्टिं. Very nice. विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान्. विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान्.
विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिम् तेष्वेष सूक्ष्मात् तेष्वेव तेष्वेव सूक्ष्मात् मतया निजान्तः स्थितेषु विश्वेषु ददात दृष्टिम् वेरी नाइस तेष्वेव सूक्ष्मात् मतया निजान्तः स्थितेषु विश्वेषु ददात दृष्टिम् both the lines together विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेष सूक्ष्मात् तेष्वेव सूक्ष्मात् मतया निजान्तः स्थितेषु विश्वेषु ददात दृष्टिम् very nice next who is there Anita ji Yes, ma'am. विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया जितांसम् मतया निजान्तः oh sorry तेष्वेव सूक्ष्मात्मतया निजान्तः okay we'll break anyway so that place we'll always give a break okay तेष्वेव सूक्ष्मात्मतया निजान्तः okay sir is not there ma'am okay sir when will we put sir is if you are going to say it continuously without a break okay okay so here right now don't give that sir sound okay तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददात दृष्टिम् you will get the space for breathing otherwise see yes. it is like without the is sound you can say like what you said now तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददात दृष्टिम् now if you do that s sound then it will become तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददात दृष्टिम् okay it will be a continuous one depends on how you are going to chant okay okay right now we are all doing it slowly only so we may have to give a break over that time you just say nijantah okay but later on maybe if you are really your chanting is really fast then you can add that is and do it continuously okay ma'am so that it is not wrong that you are pronouncing the is sound over there it is the sandhi over there the sandhi will come only when there is no space okay thank you right next where were we Anita ji continue ततस्त्वदीयादयिनाभिरन्ध्राद् ततस्वदीयाद् अयिनाभिरन्ध्राद् ma'am it is tataswadiyadayi isn't it so what we are saying here tatastwadiyad ayinabhirandrat you can say that or you can say tatastwadiyad ayinabhirandrat it's okay both are okay tataswadiyad if you are saying I very specifically then you have to be very specific here tatastwadiyad okay or say it continuously like
ततस्त्वदीयादैराभिरन्ध्रात्. Okay, say it like this. Yeah, okay. The break at ya and do dai. Okay, that is better. Ah, Okay. there is no break. See here. Tatasvadiya daina virandra. Correct. Okay. ततस्त्वदीयादैनाभिरन्ध्रात्. Okay. Okay. Tatasvadiya daina virandrat. Tatasvadiya daina virandrat. उदञ्चितं किञ्चन दिव्यपद्मम्. Sorry. उदञ्चितं किञ्चन दिव्यपद्मम् उदञ्चितं किञ्चन दिव्यपद्मम् उदञ्चितं किञ्चन दिव्यपद्मम्. So people who are using this Sanskrit script or Hindi script, whatever you have, in that if it is given as Nabhirandhra and then it starts with Du. Okay, that Du we are splitting it as Id plus U. Okay, so that is why it comes at Nabhirandhrad. Okay, then the next part we start with Udanchita. Okay, so you can mark the split over there as Id plus U. Okay, right. It's given in separate sentences here, ma'am. So How is it given? it is Tatasvadiya daina virandrat. After that, Udanchitam is given. Separate word. Then it is okay. If it is given as Id, that is Randhrad, and then they start with Udanchitam, it is okay, correct. If it is not given like that, you can mark it in your book or whatever you have material. Okay. Where were we? Here, next. निलीन निःशेष पदार्थमाला. निलीन निःशेष पदार्थमाला. निलीन निःशेष पदार्थमाला. संक्षेपरूपं मुकुलायमानम्. संक्षेपरूपं मुकुलायमानम्. संक्षेपरूपं मुकुलायमानम्. Very nice. ततस्त्वदीयादैनाभिरन्ध्राद् उदञ्चितं किञ्चन दिव्यपद्मम्. ततस्वदीयादैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम्. One more time. ततस्वदीयादैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम्. निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम्. निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम्. निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम्. Very nice. Both lines together. ततस्वदीयादैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम्. निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम्. Very nice. Okay, next. Deepti ji. Yes, ma'am. ततस्त्वदीयादैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम्. निलीननिशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्. Very nice. The 11th one, can you repeat? Yes. तदेतदम्भोरुहकुड्मलं ते. तदेतदम्भोरुहकुड्मलं ते. तदेतदम्भोरुहकुड्मलं ते. कलेबरात्तोयपथे प्ररूढम्. कलेबरात्तोयपथे प्ररूढम्. कलेबरात्तोयपथे प्ररूढम्. कलेबरात्तोयपथे
कले बहिर्निरीतं परितस्फुरद्भिः बहिर्निरीतं परितः स्फुरद्भिः बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिद्वान्तमलं न्यकृत् sorry wait I have marked so many things on my book that my words are not visible now. So sorry. न्यकृतन्तं Where were we? स्वधामभिद्वान्तमलं न्यकृन्तत् स्वधामभिर्ध्वान्तमलं न्यकृन्तत् स्वधामभिर्ध्वान्तमलं न्यकृन्तत् स्वधामभिर्ध्वान्तमलं न्यकृन्तत् स्वधामभिर्ध्वान्तमलं न्यकृन्तत् वेरी गुड तदेतदम्भोरुहकुड्मलं ते कलेबरातो यपथे प्ररूढम् तदेतदम्भोरुहकुड्मलं ते कलेबरात्तोयपथे प्ररूढम् तदेतदम्भोरुहकुड्मलं ते कलेबरात्तोयपथे प्ररूढम् वेरी नाइस निलीननिःशेषपदार्थमाला sorry yeah. बहिर्निरीतं परितस्फुरद्भिः स्वधामनिर्ध्वान्तमलं न्यकृन्तत् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्ध्वान्तमलं न्यकृन्तत् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्ध्वान्तमलं न्यकृन्तत् वेरी नाइस 2 lines together ओके तदेतदम्भोरुहकुड्मलं ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्ध्वान्तमलं न्यकृन्तत् once more okay तदेतदम्भोरुहकुड्मलं ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्ध्वान्तमलं न्यकृन्तत् next Purna Chandraji Yes, ma'am. tell this ma once 11 Yes, ma'am. तदेतदम्बोरुहकुड्मलं ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्ध्वान्तमलं न्यकृन्तत् okay next Purna Chandraji you continue okay संपुल्लपत्रे नितरां विचित्रे संपुल्लपत्रे नितरां विचित्रे संपुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे तस्मिन् भवद्वीर्यधृते सरोजे तस्मिन् भवद्वीर्यधृते सरोजे नेक्स्ट सपद्मजन्मा विधिराविरासीत् सपद्मजन्मा विधिराविरासीत् सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः स्वयं प्रबुद्धा किल वेदराशिः
स्वयं प्रबुद्धा किल वेदराशिः Right. संफुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे Very nice. सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः सपद्मजन्मा विदराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः सपद्मजन्मा विदराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः 2 lines together, ma. सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विदराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः Very nice, very nice. Next, who is there? मला मॅम Come. Tell me. सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः Okay, the last one you will see. Now here this shloka is very famous and very important shloka, which everybody says this when you are not well. Okay, so when you are not well, you need to just keep chanting this shloka. It is almost, most of them have found out that this actually works for you. Okay, so this shloka is very important. Kamalaji, can you please repeat with me? Okay. Yes, ma'am. अस्मिन् परात्मन्ननुपात्मकल्पे अस्मिन् परात्मन्ननुपाद्मकल्पे अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः त्वमित्तमुत्थापितपद्मयोनिः त्वमित्तमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिम् अनन्तभूमा मम रोगराशिम् अनन्तभूमा मम रोगराशिम् निरुन्धिवातालयवास विष्णो निरुन्दिवातालयवास विष्णो निरुन्दिवातालयवास विष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्थापितपद्मयोनिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः Very nice. अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो अनन्तभूमा मम रोगराशिं निरुन्दिवातालयवास विष्णो अनन्तभूमा मम रोगराशिं निरुन्दिवातालयवास विष्णो Very nice. अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः
अनन्तभूमा मम रोगराशिं निरुन्दिवातालयवास विष्णो. Very nice. So here, this particular last one, the 13th shloka of the 8th dashakam, as I said, this was actually, it actually became very popular by Periva when he had, he had recommended this to a poor lady who actually could not afford her husband's treatment. I think it was for cancer or something like that. She could not afford it, so she went and she told him about this. Then he had recommended or suggested this to her, and what she did was every day she used to chant this 108 times. Every day she used to chant. So for around, I think, one mandalam, something like 48 days or something, she kept on chanting this with so much of faith and devotion. Then later on she found that her husband was recovering well. Even the doctors were surprised how this happened actually. So that is the power of this mantra. As such, if you see, Narayaniam itself is quite powerful, but here this is something which was prescribed by Periva himself. So this that is why this shlokam has got that much of importance. Okay, so otherwise this dashaka 8 itself is very it's very effective, but this 13th verse is actually meant for your illness and all. So any kind of illness or anything, just keep chanting this. Maybe it's for your family member or anybody, just chant this, keep on chanting this. Just chanting is not enough. With full faith and devotion, if you do it, you will really see that there is an effect. This has been actually experienced by many of the people. Many of them have experienced this kind of magical power which is there in this shloka. So you can actually do this. Then I wanted, when we are talking about this illness and all, I wanted to teach you this Subramanya Bhujangam also, which we will do later on. Okay, right. So what is the time now? Okay, we still have 10 minutes. We'll just do a quick revision of what we learned today, 8th to 13th shloka. Okay, Dashakam 8. So after Kamala ji, who comes? Lakshmi ji? Sridevi ma'am. Okay, Sridevi ji. Tell me. 8th shloka. First shloka ma'am. 8th linda arambham. Okay, so we'll start from first also, no problem. That's okay. We have time. Okay. एवं तावत् प्राकृतः प्रक्षयान्ते भ्रामे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्तत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्. Very nice. Next. सरस्वती मैम. Saraswati ji. सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिता च रजनीद्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहोरतोऽस्य रात्रिम्. Here the last line, the second line you tell again. Nidratyasau tvayi niliya samam swasrishtaihi nimittika pralayamahuratoऽस्य ratrim. निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहोरतोऽस्य रात्रिम्. It is not ho. माहोरतोऽस्य नैमित्तिकप्रलयमाहोरतोऽस्य रात्रिम्. Saraswati ji, again I think you are saying maho. It is not maho.
It is Mahu. Mahu. Because it is Naimittika Pralayam. Mahurato. Ahu means rain. Okay. Ahu. So Ahur Ratosya Ratrim. Mahuratosya ratrim. Correct. Very nice. Next ma after Saraswati ji. Lakshmi ji. Third one. अस्मातृसां अस्मातृसां पुनरगमुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं सबवत् प्रसादात् प्राक् ब्रह्मकल्पजनुषां सपरायसां तु सुब्धा प्रबोधन समास्ति तदा विसृष्टिः. Very nice. Okay. Fourth one. Next. Who is there? After Lakshmi ji. Yaar ma. Purna Chandra ji. कृष्ण पञ्चाशदब्दमधुना स्ववयोर्थरूपम् एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्ययाति जनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्. Very nice. I said the same thing now. Which one? I repeated the same sloka again. Oh, you said this. Okay. Right. Then you say the fifth one also. Next one also I repeated. That also you said. Neena. Okay, then you tell it later on then. Someone else. Okay. Madam, sorry, madam. Just now I Prema joined. ji, say fifth one. 51, madam. Sorry, fourth one. पञ्चाशदब्दमधुना स्ववयोर्थरूपमेकं परार्धमधिवृत्य हि वर्तदेशौ तत्रान्त्यात्रिजनितात् कथयामि भूमन् पश्चाद्दिनावदरेण च भवद्विलासान्. Enough ji. One only. So one is fourth. Madam, you said fifth one, so I read fourth one. No problem. It's okay. One is enough. Fifth one. Now, who is there after Prema ji? Yarpa. Ma'am, I have not recited, should I? You tell, Anita ji. दिनावसानेऽथ सरोजयोनिः शुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति च त्वज्जठरं समीयुः तदेदमे काणवमास विश्वम्. Very nice. Next, Kamala ji. Me. Oh, sorry, Deepti ji. Deepti ji. Yeah. Taveva veshe panirajasheshe. No, it's not Taveva. It is Taveva veshe. Yeah. Taveva veshe panirajasheshe. Panirajisheshe. G is there, huh? In my book it is J only. Paniraji. Iki matra, small e. Okay, I put it. Paniraji is on the Adishesha. Fine. तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने श्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा. Very nice. Next. कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन तत्रा किल जीवदाम्ना. Very nice. Okay, Purna Chandra ji, you can say the next one. Yes, ma'am. चतुर्गणा चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः
प्रथमः प्रबुद्ध प्रबोधयत्वं किल विश्वनाथ. Here. कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ. It is not prabodha. कालाख्यशक्तिः प्रथमः प्रबुद्ध प्रबोधयत्वां किल विश्वनाथ. Correct. Very nice. Okay. Next. श्रीदेवी विभुत्यचत्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात् मदया निजान्तकः स्थितेषु विश्वेषु दत्तात दृष्टिम्. Very nice. Saraswati ji. ततस्त्वदीया दयिनाभिरन्द्र उदञ्चितं किञ्चन दिव्यपद्मं निलीननिशेषपदार्धमाला संक्षेपरूपं मुकुलायमानम्. Here, it's okay. What you said is okay. Here, just the pronunciation a little bit. Nilina nishesha. Okay. Instead of saying nishesha, say nishesha. निलीन निशेष पदार्धमाला संक्षेपरूपं मुकुलायमानम्. Okay. Next. Who was there after Saraswati ji? Last time who said? I think myself. तदेतदम्बो रुहगुट्मलं ते कलेबरातो यपते प्ररूढं बहिर्निरीतं स्फुरद्भिः स्वतामभिर्द्वान् तमलं यकृन्तत्. Very nice. Next. संफुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासे स्वयं प्रबुद्धाखिलवेदराशिः. Very nice. अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णु. Very nice. Okay. Lakshmi ji, Samapana Shloka. Lakshmi ji. नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययं. नारायण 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 नारायण. श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव. श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव. श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. हरिः ओम. श्री गुरुभ्यो नमः. हरिः ओम. हरि ओम. Thank you. Harihi Om. हरि ओम मैम, धन्यवाद. Thank you. Thank you, ma'am. Thank you, ma'am.